स्कन्दलहरी श्रियै भूया श्रीमच्छरवणभवत्वं शिवसुतः प्रियप्राप्यै भूया प्रतनगजवक्त्रस्य सहजा त्वयि प्रेमोद्रेकात् प्रकटवचसा स्तोतु मनसा मयारब्धं स्तोतुं तदिदमनुमन्यस्व भगवन् निराबाधं राजच्छरदुदितराकाहिमकरा प्ररूढज्योत्स्ना भास्मितवदनषट्कस्त्रिनयनः पुरः प्रादुर्भूय स्फुरतु करुणापूर्णहृदयः करोतु स्वास्थ्यं वै कमलदलबिन्दूपमहृदि न लोकेऽन्यं देवं न तजनकृतप्रत्ययविधिं विलोके भीतानां निखिलभयभीतैकशरणं कलौ कालेऽप्यन्तर्हरसि तिमिरं भास्कर इव प्रलुप्तानां भोगेष्वपि निखिलभोगान् वितरसि शिवस्वामिन्देवाश्रितकलुषनिःशेषेण गुरो भवत्वान्तद्वंसे मिहिरशतकोटिप्रतिभटा शिवप्राप्यै सम्यक् फलितसदुपायप्रकटना ध्रुवं त्वत्कारुण्ये कलिरपि कृतीभूतविभवः अशक्तानां कर्मस्वपि निखिलनिःश्रेयसकृतौ पशुत्वग्रस्तानां पतिरसि विपाशत्वकलने प्रशस्तानां भूम्नां निधिरसि निरोत्थानि च शुचाम् अशक्तानां कर्ता जगति द्रुतशक्तिः किल भवान् रुषार्तानां हर्ता विषयी विषयानां घटयिता तृषार्तानां काले परममृतवर्षी घन इव मृषाज्ञानार्तानां निखिलविचित्सा परिहरो विषग्रस्तानां त्वं सकलभयहर्ता विलससि रसाधिक्यं भक्तैरधिकमधिकं वर्तय विभो प्रसीद त्वं भूयः प्रकटय चिदानन्दलहरीम् असारे संसारे सदसति न लिप्तं मम मनः कुसीदं भूयान्मे कुशलवति निःश्रेयसपथे महामोहारण्ये विचरति मनस्तन्नियमया न हन्तां निःशेषीकुरु करुणया त्वं स्वप्नय मां महीयो माहात्म्यं तव मननमार्गे स्फुरतु मे महत्सोमाकारे त्वयि मतिजुषिष्यात्मनुतमः क्षाभं स्निग्धं वदनकमलेभ्यः प्रसृमरं मिलत्कारुण्यार्द्रं रुदितभुवनार्तिस्मितमिदं पुलिन्दापत्यस्य प्रकटपुलकोद्रेकजनकं दलद्धैन्यं केदं हरतु सततं न सुरगुरो अतीतो ब्रह्मादीन् कृतिमुखकृतः कारणपतीन् क्षितिस्तोयं वह्निर्मरुदसि वियत्तत्वमखिलं पतिः कृत्यानां त्वं परिणतचिदात्मेक्षणवतां धृतिस्त्वं ध्यातः सन्दिशसि निजसायुज्यपदवीं त्वदात्मा त्वच्चित्तस्त्वदनुभवबुद्धिस्मृतिपदः त्वया व्याप्तं सर्वं जगदिदमशेषं स्थिरचरं सदा योगी साक्षात् भजति तव सारूप्यममलं त्वदायत्तानां किं न हि सुलभमष्टौ च विभवाः कति ब्रह्माणो वा कति कमलनेत्राः कति हराः कति ब्रह्माण्डानां कति च शतकोटिष्वधिकृताः कृताज्ञा संतस्ते विविधकृतिरक्षाभृतिकराः
अतः सर्वैश्वर्यं तव यदपरिच्छेद्य विभवम् नमस्ते स्कन्दाय त्रिदशपरिपालाय महते नमः क्रौञ्चाभिज्ञासुरदलनदक्षाय भवते नमः शूरक्रूरत्रिदशरिपुदण्डात्वरकृते नमो भूयो भूयो नतिकृदवने जागरवते शिवस्त्वं शक्तिस्त्वं तदुभयतमैक्यं पृदगसि स्तवे ध्याने पूजा जपनियममुख्येष्वभिरताः भुवि स्थित्वा भोगान् सुचिरमुपभुज्य प्रमुदिताः स्थाने तत्तदनु पुनरावृत्तिविमुखाः गुरोर्विद्यां लब्ध्वा सकलभयहन्त्रीं जपपराः पुरश्चर्या मुख्यक्रमविधिजुषो ध्याननिपुणाः व्रतस्थैः कामौघैरभिलषितवाञ्छां प्रियभुजा स्थिरं जीवन्मुक्ता जगति विजयं ते सुकृतिनः शरज्योत्स्ना शुभ्रं स्फटिकनिकुरम्बाभरुचिरं स्फुरन्मुक्ताहारं धवलवसनं भावयति यः परोहत्कारुण्यामृतबहुलधाराभिरभिता स्थिरं सिक्तात्मा वै स भवति च विच्छिन्ननिगडः वृथा कर्तुं दुष्टान् विविधविषवेगान् शमयितुं सुधारोचिष्कोटिप्रतिभटरुचिं भावयति यः अधः कर्तुं साक्षात् भवति विनतासूनुमचिरा विधत्ते सर्पाणां विविधविषदर्पापहरणं प्रवालाभापूरे प्रसरति महस्ते जगदिदं दिवं भूमिं काष्ठा सकलमपि संचिन्तयति यः द्रवीकुर्याच्चेतस्त्रिदशनिवहानामपि सुखा भुवि श्रीणां पुंसां वसयति तिरश्चामपि मनः नवाम्भोदश्यामं मरकतमणिप्रज्ञमथवा भवं तं ध्यायेद्यो भवति निपुणो मोहनविधौ दिविष्टानां भूमावपि विविधदेशेषु वसतां नृणां देवानां वा वियति चरतां पत्रिफणिनां कुमारश्रीमंस्त्वां कनकसदृशाभं स्मरति यः समारब्धस्तम्भे सकलजगतां वा प्रभवति समस्तद्युस्तानां प्रबलपृतनानां सवयसां प्रमत्तव्याघ्राणां कीटिहयगजानां च सपदि छटात्कारैः साकं सहकृतमहाधूमपटला स्फुटाकारं साक्षात् स्मरति यदि मन्त्री सकृदपि हठादुच्चाटाया प्रभवति मृगाणां सपततां पटुर्विद्वेषे स्याद्विधिरचितपाशं विघटयन् स्मरन् घोराकारं तिमिरनिकुरुम्बस्य सदृशं जपन्मन्त्रान् मर्त्याः सकलरिपुदर्पक्षपयिता सरुद्रेणौपम्यं भजति परमात्मन् गुहविभो वरिष्ठः साधूनामपि च नितरां त्वद्भजनवान् महाभूतव्याप्तं कलयति च योऽध्याननिपुणः सभूतैः सन्त्यक्तस्त्रिजगति च योगेन सरसः गुहस्वामिन्नन्तर्थहरयति यस्त्वां तु कलयेन् जहन्मायो जीवन् भवति स विमुक्तः पटुमतिः शिवस्वामिन् गौरीप्रियसुतमयूरासनगुहे त्यमुन्युक्त्वा नामान्य किल दुरितौगान् क्षपयति
इहासौ लोके तु प्रबलविभवः संसु विचरन् विमानारूढोऽन्ते तव भजति लोकं निरुपमम् तव श्रीमन्मूर्तिं कलयितु मनीषोऽहमधुना भवत्पादाम्भोजं भवभयहरं नौमि शरणम् अतः सत्यात्रीसप्रमदगणनाथात्मज विभो गुहस्वामिन् दीने वितनुमयि कारुण्यमनिशम् भवायानं दाप्थे श्रुतिनिकरमूलार्धमखिलम् निगृह्य व्याहर्तुं कमलजमस्तकं तु सहसा ब्रुवाणस्त्वं स्वामी क्षितिधरपते देशिकगुरो गुहस्वामिन् दीने मयि वितनुकारुण्यमनिशम् अगस्त्यप्रष्टानामलहृदयाब्जैकनिलयम् सकृत्वानध्यातं पदकमलयुग्मं तव मया तथापि सृजन्तिस्थलनिलयदेवेश वरदा गुहस्वामिन् दीने मयि वितनुकारुण्यमनिशम् रणे हत्वा शक्त्या सकलधनुजांस्तारकमुखान् हरिब्रह्मेन्द्राणामपि सुरमुनीनां भुवि नृणां मुदं कुर्वाणः श्रीशिवशिखरिनादत्वमखिलां गुहस्वामिन् दीने मयि वितनुकारुण्यमनिशम् शरद्राकाजैवातृकविमलषड्वक्त्रविलसद्विषड्बाहो शक्त्या विदलितमहाक्रौञ्चशिखरेन् हृदावास श्रीहल्लकगिरिपते सर्वविदुषां गुहस्वामिन् दीने मयि वितनुकारुण्यमनिशम् महान्तं केकीन्द्रं वरद सहसारुह्य दिविषा गणानां सर्वेषामभयदमुनीनां च भजताम् वलारातेः कन्यारमण बहुपुण्याचलपते गुहस्वामिन् दीने मयि वितनुकारुण्यमनिशम् महद्ब्रह्मानन्दं परशिवगुरुं सन्ततलसत् कोटिप्रज्ञं सकलदुरितार्तिघ्नममलं हरिब्रह्मेन्द्रामरगणनमस्कार्य चरणम् गुहं श्रीसङ्गीतप्रियमहमन्तद्रुति भजे इति श्रीस्कन्दलहरी सम्पूर्णम्।